सा मित्रा वरुणसदनात् उच्चरन्ती त्रिषष्टिं वर्णानत्र प्रकटकर्णैः प्राणसंगात् प्रसूतान् तां पश्यन्तीं प्रथममुदितां मध्यमां बुद्धिसंस्थां वाचं वक्त्री कर्णविशदां वैखरीं च प्रपद्ये। एवं वाचां यः पश्यन्ती दशातः स्थूलं स्थूलतरं स्थूलतमं रूपं अभिविज्यते तद केवलं स्फुट व्यक्तवर्णाक्षर उच्चारणवताम् एव न भवति। तदहर्जात शिशोः अपि रुरुदुषोः अपि यदानीं तस्य मूलम् आरभ्य मूलाधारम् आरभ्य वाचाम् उद्गमनं भवति, उपरि गच्छति, सा तत्रापि कुण्डलिन्याः एव प्रसरः भवति इति प्रपंच विवरणकार ये नामधेयः प्रयोगकर्मदीपिकाकारस्य मतं वर्तते। कुण्डलिन्या एव पश्यन्त्यंशो अयं भवति। तो ये पश्यन्त्यादीनि कुण्डलिन्याम् एव अन्तर्भूतानि। कुण्डलिनी शक्त्याः अभ्यन्तरे पश्यन्त्यादि दशाः भवन्ति। कुण्डलिनीमपि कुण्डलिन्या एव पश्यन्ति अंशोऽयं भवति। परावाक् तस्य अंशस्य नानास्यन्दनं प्रसरणम्। कुण्डलिन्या एव प्रसरणं नादसंगादित्र पश्यन्ति मध्यमा भावः इति विविध पदमादिरूपे इति। ये तर्हि एव परा पूजायाम् अस्माभिः किं क्रियते? वैखर्यादि वाचां नादद्वारा परा पश्यन्ति मध्यमा पश्यन्ति परा इति क्रमेण प्रविलापनम् एव स्तवनम्। स्वरसतोपि यत् अनचकमहलाकारः नादः यः प्रसर्वति स्वरसतोपि यत्नं विना एव प्रसर्वति तस्य नादस्य अनुसन्धानं भवति वस्तुतः स्तवनम्। किं वर्तते? तव च कः किरणस्तुतिरम्बिके सकल शब्दमयी किल ते तनु निखिलमूर्तिषु मे भवदन्वयो मनसि यासु बहिः खसरासु च शमिता शिवे जगति जातमयत्नवशादितं स्तुतिजपार्चन किञ्चन वर्जिता न खलु काञ्चन कालकलास्ति मे। काचन कालकलास्ति तत्र तव च का किल स्तुतिरम्बिके यत्किमपि वचो विहुच्चार्यते मनसा चिन्त्यते बुद्ध्या ऊह्यते तत्सर्वं भगवत्याः स्तुतिरेव। जपो जल्पः यत्किमपि जल्पजातं तत्सर्वं जप एव। तो अत्र उच्यते विविधानि पदमानि विसरणप्रकारस्य अविधाननादावस्थानम् इत्येवं निर्देशः। विविधानि पद्मानि त्रिदलचतुर्दलादि पदमानि त्रिगुणित षड्गुणितादि अन्यत् यन्त्रपदमानि च गृह्यन्ते। वक्षति च त्रिचतुः। अविधानीं चतुः त्रिचतुः इति इत्यस्य को अभिप्रायः? तत्र केषाञ्चित् मते मूलाधार चतुर्दलस्य कर्णिकायां त्रिकोणं भवति। त्रिकोणम् अपि चक्रतया गण्यते। यंत्र मंत्र देवतादि सकल जगन्मयी मंत्र देवतादि शास्त्रीयार्थानां सकल लौकिक व्यवहार वाक्य तदर्थानामपि ग्रहणं स्यात्। तद्दलावच्छिन्न कर्णिका भूपुर तद्दला त्रिकोण त्रिकोण त्रिगुणित षड्गुणित यंत्र पदवानि। अन्यत्र एकः श्लोकः वर्तते तत् केवलं कौलिकागमे एवं स्वीक्रियते। स्वाधिष्ठाने यत् षट्पत्रं कमलमुदितं तस्य या कर्णिकाख्या तस्मिन्नन्तः किं वर्तते? यत्तदोंकारपीठं तस्मिन्नन्तः कुजभरणतां कुण्डलीतः प्रवृत्तां श्यामाकारां सकलजननीं सन्ततं भावयामि। स्वाधिष्ठान चक्रे
षट्तलमध्ये त्रिकोणं त्रिकोणस्य अभ्यन्तरे भवति कुण्डलिनी शक्तिः तस्यां सम्पूर्णं निग्रहीत् यत् किमपि वचोभिः शाब्दी सृष्टिः आर्थी च सृष्टिः तस्यां कुण्डलिन्यां सम्पूर्णं निगृहीतं वर्तते। तदाह सुषुम्नायां मूलाधारान्वयतः सुषुम्ना अपि इह मूलाधारगत इव गृह्यते। तत्र सुषुम्ना नाडी यद्यपि ये अत्र हठयोः प्रदीपकाकारेण तु मूलाधार एव सुषुम्ना नाड्याः स्थानं प्रोक्तम्। ब्रह्मनाडी एव सुषुम्ना नाडी। कफादिभिः कफवातादिभिः सुषुम्ना नाड्याः मुखं पिहितं भवति। तत्र कुण्डलिन्याः कुण्डलिनी सुषुम्ना नाड्याः मुखं स्वमुखेन पिदधति। मुखस्य पिधानं भवति कफादिभिः कफ इत्यस्य अतिरेकेण सुषुम्ना नाड्याः मुखं अवरुद्धं भवति। तत्र भस्त्रिका प्राणायामेन यद्वा प्राणायामेन तस्य कफ इत्यादीनां पिधानम् अपगच्छति तदनन्तरं कुण्डलिनी तस्मिन् प्रविशति। तो दण्डाहत इवोरगी इति लिखितं हठयोग-प्रदीपिकायां यथा काचित् सर्पिणी दण्डेन परिणता झटिति व्युत्थिताः भवति एवमेव कुण्डलिनी शक्तिः प्राणायामादिभिः तत्र हठयोग-प्रदीपिका नाम्ना एव हठयोग-प्रदीपिका वर्तते। तत्र हठचर्या प्रमुखम्। अन्यथा कुण्डलिनी या भगवती दुर्गा सप्तशत्यां यद्वा अन्यत्रापि स्तुत्यादिभिः गायत्रीरूपेण या भगवती साधारणतया आराध्यते सा एव भगवती कुण्डलिनी रूपेण योगिनां मूलाधारचक्रे तिष्ठति। तो सा एव स्तुति अभ्यर्चना इत्यादिभिः भावेन अपि सा जागर्ति, प्रार्थितापि जागर्ति। कुण्डलिन्याः प्रार्थना क्रियते भगवत्याः यद्वा गुरूपदिष्ट उपायेन इति लिखितं तंत्रशास्त्रे गुरूपदिष्ट उपायेन तत्र प्राणायामादिभिः नादानुसन्धानादिभिः केनचित् अन्यतमेन उपायेन गुरुणा उपदिष्ट उपायेन गुरोः विना तत्र ग्रन्थादि अवलोक्य तत्र उपायाः न साधनीया तेन शरीरे रोगः अपि जायते उन्मादश्च भवति। अतएव गुरूपदिष्ट उपायेनैव कुण्डलिन्याः जागरणं क्रियते। मूलाधारे सुषुम्नायाः मूलोद्देश अन्तर्भागे एव आत्मानं वेष्टयति स्वरूपमेव बलयाकारेण स्पन्दयति। यद्यपि निष्पन्दायाः परावाक् स्वतः स्वरसतोऽपि तस्मिन् स्पन्दनं न भवति। परावाक् यतो हि परमेश्वरेण अविनाभावभूता परमेश्वरश्च प्रसरः न भवति। प्रसरो निमेषः परमेश्वरे इच्छाशक्तिसंयोगेन भवति। नो चेत् तत्र परमेश्वरः भवति विश्रान्तिदशा परमेश्वरस्य भवति। तस्मिन् उच्छलनं शिश्रिक्षोन्मेषः भवति। इच्छादि आदौ परमेश्वरी अविनाभावभूता इच्छाशक्तिर्भवति तया भवति उन्मेषः। ततः भवति पराधिकारेण यद्वा वामा ज्येष्ठारौत्री अम्बिका यद्वा परां पश्यन्ति मध्यमा वैखरीति रूपेण प्रसरः। गुणत्रयेति कुण्डलिनी रूपा सती स्वाकारं मावर्तयत इत्यर्थः। स्थापयति स्वस्वरूपं तथा अवस्थापयति इत्यर्थः। वेष्टनं इह न मध्यस्थस्य वस्त्वन्तरस्य परिवेष्टनं किन्तु वलयाकारापत्ति मात्रमेव इति एतावत् उक्तम् इति अवधेयम्। अत्र किञ्चित् भेदः वर्तते। हठयोग-प्रदीपिका सिद्धसिद्धान्तपद्धतिः अन्यत्र च तत्र स्वयंभू बाण इतर लिंगान् वेष्टयति। मूलाधारे बाण स्वयंभू लिंगं वेष्टयति किन्तु अत्र अस्य मते प्रपंचसार भगवत पूज्यपादानां मते और विवरणकार मते और अस्य टीकाकार मते अपि वेष्टनम् इह न मध्यस्थस्य वस्त्वन्तरस्य परिवेष्टनम्। तो इदानीं
कुण्डलिन्याः स्वाधीतग्रन्थदिशा कुण्डलिन्याः स्वरूपं स्थानं च निरूप्यत लिख्यता यदि एवं पृच्छ्यते तर्हि अत्र न लेखनीयं यत् बाण स्वयंभूलिङ्गं परिवेष्टित सार्धत्रिवलयाकारा सा स्वमुखेन सुषुम्ना ब्रह्मनाड्या मुखं विदधति मूलाधारे स्थिताः तत्तु ग्रन्थान्तरे लिखितम् अस्मिन् प्रसङ्गे वेष्टनं विह न मध्यस्थस्य वस्त्वन्तरस्य परिवेष्टनं किन्तु वलयाकारापत्तिमात्रम् एव एतावद् उक्तम् इति अवधेयम् मुहुर्वेष्टनम् एव मुहुरिति वेष्टनावृत्तिसङ्ख्या एकवारम् अपि वेष्टनं भवति द्विवारम् अपि वेष्टनं भवति बहु नाम वारं वारं तत्र सार्धत्रि सङ्ख्याम् अवीक्ष्य वेष्टनम् इति उक्तम् तथा विधवेष्टनसङ्ख्यां च अभिप्रेता ताम् उभयीमपि दर्शयति इत्यर्थः ताम् उभयीमपि दर्शयति मूले गुणयेदिति कुण्डलिनी स्वाकारम् इति शेषः मूले कुण्डलिनी नामतः अपि कुण्डलिनी कुण्डलाकृतिः इति कुण्डलं भवति कटक तत्र वलयाः भवन्ति वलयाकृतिः सार्धत्रिवलयाकृतिर्भवति कुण्डलिनी स्वाकारम् इति शेषः यदा किं वर्तते त्रिंशो अथ इत्यादेः तात्पर्यमाह यन्त्र इति अच्छा पठ्यताम् सर्वादौ एकवारं प्रपञ्चसारः पठ्यते यतोहि बहुकालात् तत्र कुण्डलिन्याः आत्मविस्तारक्रमः अप्यक्तं प्रलपति यदा कुण्डलिनी तदा मूलाधारे विसरति सुम्नावेष्टनी मुहुः त्रिचतुः पञ्च षट् सप्त चाष्टशो दशसोऽपि च अथ द्वादश पञ्चाशत् भेदेन गुणयेत्क्रमात् यदा त्रिंशोऽथ गुणयेत् तदा त्रिगुणितायुः शक्तिः कामाग्निनादात्मा गूढमूर्तिः प्रतीयते। अच्छा इदानीम् अत्र मूलम् एकवारम् अवलोक्यते यदा त्रिशोऽथ गुणयेत् तथा त्रिगुणिता विभुः शक्तिः कामाग्निनादात्मा गूढमूर्तिः प्रतीयते त्रिंशः गुणयेत् त्रिशः गुण त्रिवारं तदानीं गूढमूर्ति त्रिशो अथ गुणयेत् तदा त्रिगुणिता विभुः एकगुणिता इति त्रिगुणिता भवति गुणत्रय अनुरोधेन एवम् आत्मानं गुणयन्ती कुण्डलिनी एव यन्त्रमन्त्रदेवतादि सकल जगन्मयी इत्याह तो संपूर्ण यंत्रादो यदा श्रीचक्रम वर्तते और अन्यत्र भी यंत्रे तत्सर्वं संपूर्णं सृष्टिः तत्र निहिता भवति मन्त्रेऽपि संपूर्णं शाब्दी सृष्टिः भवति मन्त्रे निहिता भवति आर्थी सृष्टिः भवति यन्त्रादो निहिता तत्र यन्त्रमन्त्रदेवतादि सकलजगन्मयी कुण्डलिनी भवति त्रिगुणितयन्त्रस्वरूपिणी इत्यर्थः त्रिकोणसम्बन्धात् त्रिबीजात्मकान् मंत्रान् अस्याः विभूतित्वेन गणयति कथयति शक्तिरिति गूढ़मूर्तिः शक्तिः तदा प्रतीयत इत्यन्वयः गूढ़मूर्तिः गुप्तमूर्तिः प्रतखातमूर्तिः भगवत्या भवन्त्येव ये बालरविद्युतिमिन्दुकिरीटां तुङ्गकुचां नयनत्रययुक्तां स्मेरमुखीं वरदाङ्कुशपाशा भीतिकरां प्रभजे भुवनेश्यं स्थूला मूर्तिः वर्तते सावयव और गूढ़ा मूर्ति ही भवति कुंडलिनी शक्ति कुंडलिनी गूढ़ मूर्ति ही गुप्त मूर्ति मूर्तिं विशिनष्टि कीदृशी मूर्ति ही कामाग्निनादात्मना कामः कामबीजं मध्यबीजानि इत्यर्थः ये मध्यबीज अत्र मध्यबीज बाला बीजस्य अक्षरत्रयं बीजत्रयं अपेक्षा मध्यबीजं भवति मादनबीजं ककार लकार ईंकार नादः बिंदु इत्यादि तत् अस्य अपेक्षया आगमशास्त्रेऽपि या मात्रा त्रिपुशीलता तनुलसत् तन्तुस्थिति स्पर्धिनी वाग्बीजे प्रथमे स्थिता तव सदा तामन्महे ते वयं शक्ति कुंडलिनी इति विश्वजनन व्यापार बद्धोद्यमा
ज्ञात्वेत्थं न पुनः स्पृशन्ति जननी गर्भैरभकत्वं यो शक्ति कुंडलिनी इति विश्वजनन अस्य केषाञ्चित् मते ये कामबीज अपि अर्थः भवति। तो कामराजम कामः कामराजबीजं मध्यमबीजानित्यर्थः अग्निर्वाग्भवः प्रथमबीजः। प्रथमबीजः भवति अग्निः ऐंकारः, मध्यमबीजः भवति क्लींकारः प्रथम कामबीजम् और तृतीयबीजः भवति नादप्रधानानि तृतीयबीजः। तो एवं कामाग्नि नादात्मा मूर्तिमन्त्रोद्धारः वा दर्शितः। कामः ईकारः, अग्निः रेफः, नादो हकारः, आत्मा बिन्दुः, तम हरिहर इत्येवं तत्सिद्धं भवति। हरि तत् आकार उकार मकारः नादात्मा और ह्रींकारः हृल्लेखा भवति अस्य उद्धारः। गूढमूर्ति इत्यनेन उद्धार हृल्लेखा एव तावत् अनेन लिखितम्। ये प्रयोगक्रम दीपिकाकारेण किं लिखितम् इति अग्रे अध्येष्यामः। एवमेकाक्षरं ब्रह्म यतयः शुद्धचेतसा ध्यायन्ति परमानन्दमया ज्ञानाम्बुराशयः। मूलात् वक्षति चाचार्य एव इतः अग्रे है भगवान गौतम ध्वनि ना है। आम्ही स्वामी चरण हाँ एव एवं इत्थम मूल प्रकृति अक्षर विकृति लिपि भ्रात इत्यादि ननु यदा त्रिशोऽथ गुणयेत इति सकृदेव त्रिशो गुणनम् उक्तम्। एकायाः एकस्य विभोः संख्या त्रिः संख्यया यदानीं गुणनं भवति तदानीं किं प्राप्यते? त्रिः संख्या प्राप्यते। तदाकारश्च त्रिगुणितापि अनेकविध उक्तः। कथमेतद् उपपद्यत इति उच्यते। तत्र शंका भवति कि तदाकारञ्च त्रिगुणादि अनेकविधैः उक्तम्। त्रिगुणम् एकैकस्य पुनः अवान्तरभेदाः सन्ति, तो एवं बहुविधाः प्रसरः भविष्यति। तो ये आचार्यैः यदुक्तम्, आचार्यैः यदा त्रिंशोऽथ गुणये तदा त्रिगुणिताव्युः शक्तिः कामाग्निनादात्मा गूढमूर्ति प्रकीर्त्यते तत् नवपन्नम् इति शङ्का क्रियते। विवरणकारेण तु न कृतं, कापि शङ्का नास्ति, किन्तु अत्र अग्रिमस्य 54तमस्य श्लोकस्य अवतरणिकारूपेण आदौ शङ्कां विधाय तदनन्तरं तस्य समाधानं क्रियते। तदा त्रिषु शक्तिषु विचरितासु पुनर्यस्य वर्गस्य उत्पत्ति वर्गस्य उत्पितसा तन्मूलभूता इव त्रिस्रो विशेषशक्तयः उद्यन्ति। तासामपि मूलभूतं बहुधनां त्रिंशो गुणननं यदा एकः तत्र कस्मिंश्चित् त्रिपुरा तापिनी इत्यादि त्रिपुरोपनिषदि अपि वर्तते। यद्वा अस्य वैदिकम् अपि ऋग्वेदेपि वर्तते। गौरी मिमाय सलिलानि तक्षति एकवदी द्विवदी त्रिवदी चतुष्पदी सा अष्टापदी नवपदी बभूषि सहस्राक्षरा परमे व्योमन। तो अत्र चतुष्पदी सा इति पदेन सा एका एव भगवती, सा एव गौरी प्रकाशात्मिका भगवती। यद्वा प्रकाशात्मः संवितशक्ति प्रकाशात्मिका संवितशक्तिः गौरी मिमाय सलिलानि तक्षति। सलिलानि वर्णाक्षरादि एकपदी द्विपदी त्रिपदी वाक् रूपेण प्रसरति। तो तत्र तस्याः अवान्तरभेदेषु बहुषु सदसु अपि वाक् यावत्तु एका एव भवति इति अत्र लिखितम्। तासामपि मूलभूतं शक्तिमात्रं कुण्डलिनी सतत्वं परावाक् भवति। तत्र त्रिषु शक्तिषु विसृतासु पुनर्यस्य वर्गस्य उत्पितसा तन्मूलभूता एव तिस्रो विशेषशक्तयः उद्यन्ति। त्रिषु शक्तिषु विसृतासु यस्य वर्गस्य उत्पितसा
आदौ मूलत्रिकोणं मूलपरावाग् भवति पश्यन्ति मध्यमा वैखरी अथवा ज्येष्ठा वामा रौद्री तदनन्तरम् अम्बिका अष्टकोणात्मिका अष्टवर्गात्मिका भवति। तो यस्य वर्गस्य उत्पित्सा ये उत्पित्सा भवति अ, उत्पादयितुम् इच्छा ये परस्मैपद भवति अथवा आत्मनेपदः उत्पादयितुम् इच्छा उत्पित्सा ये कथं भगवान् रामचन्द्र महाभागा उत्पित्सा एवम् उत्पित्सा तत्र उत्पादयितुम् इच्छा उत्पित्सा एवं तर्हि उत्पत्तुम् इच्छा उत्पित्सा स्वयमेव उत्पत्तुम् इच्छा तत्र किम् आकाररूपेण प्रतिपत्तिस्वरूपस्थितिरेव उत्पित्सा। तन्मूलभूता एव त्रिस्रो विशेषशक्तयः उद्यन्ति। उत्पित्सायाः यस्य वर्गस्य उत्पित्सा अवर्गस्य कवर्गस्य चवर्गस्य टवर्गस्य यस्मिन् यस्य वर्गस्य उत्पित्सा तन्मूलभूता एव त्रिस्रो विशेषशक्तयः उद्यन्ते। तदपि सामान्य शक्तिविसरणम् एव विसरणशेष एव इति सकृत् त्रिषु विष्टनस्य सकल त्रियवयव वर्गात्मकत्वं सिद्ध्यति। तत्र सामान्य शक्तिविसरण शेष एव इति सकृत् त्रिस्रो वेष्टनस्य सकल अवयव वर्गात्मकत्वं सिद्धम् अगल तत्र अष्टवर्गात्मकत्वम् एव सिद्धम्। मूले विभुरिति नाना विभवन सामर्थ्यमुक्तम्। अत्रैव वर्तते अस्य पारमार्थिकं रहस्यं वर्तते। एकैवाहं जगत्यत्र द्वितीया काममापरा पश्येता दुष्टमय्येव विशन्त्यो मद्विभूतयः। अस्मिन् श्लोके किं निगृहीतम्? अस्मिन् श्लोके बहु परमार्थरहस्यं निगृहीतं वर्तते। अस्मिन् पश्येता दुष्टमय्येव विशन्त्यो मद्विभूते प्रसरोन्मुखतया यः केवलं वाचां प्रसरमात्रम् अवलोकयति स दुष्टः। प्रसरः किं भवति? प्रतिपत्पाठमात्रेण ब्रह्मैव तनुतां गतः विद्यैव तनुतां गतः। प्रतिपत्पाठस्य ये श्लोकः महाभारते वर्तते बृहस्पतिरिन्द्राय प्रतिपत्पाठशीलस्य विद्येव क्रियते। न तस्य पारं जगाम पारं न प्राप्तवान्। प्रतिपदरीत्या प्रसररीत्या यः प्रसररीत्या यः विद्याम् अधिजिगमिष्यति स दुष्टः। यः वाचं तत्र लिखितं वक्तारं वाचं न विजिज्ञासीत वक्तारं विद्यात् वाचां प्रसरः तत्र क्वचिदस्याः परमं जगाम इत्यपि वेदे श्रुतिः वर्तते। अस्य परं पारं यः प्रसरदशायां प्रसर उन्मेषम् अनुसृत्य यः वाचां परं पारं प्राप्तुम् इच्छति ततु दुष्टः। पश्येता दुष्टमय्येव विशन्त्यो मद्विभूतयः। उन्मेष तत्र विसरदशायां वाचां अष्टवर्गेषु सम्पूर्णं वाङ्मयम् अष्टवर्गे समाविष्टम्। अष्टवर्गाणां पश्यन्त्यादि अम्बिका ज्येष्ठा ज्येष्ठा अम्बिका वामा एषु त्रिसृषु मध्यमा पश्यन्ति वैखरी और परा वाक् भवति परमेश्वरेण अविना भूता तत्र भवति ऐक्यं तत्र भवति अद्वैतम्। तो अत्र त्रिविधा पुरा प्रोक्तं त्रिगुणत्रिशो गुणनं भवति। त्रिशो गुणनं किं भवति? काममापरा एकैवाहम् अनेन वाग्भवबीजस्य उद्धारः क्रियते। एक ऐव आहम् एक इत्यनेन अस्मिन् दीर्घे सति दीर्घे कृते सति ऐ वाग्भवबीजः बीजः निष्पाद्यते। एकैवाहम्
जगति यत्र द्वितीया काममा परा काम कामबीजं द्वितीयः परा पराबीजं शक्तिबीजं तृतीयः। तो त्रिस्रेषु एक कस्मिंश्चित् तन्त्रे लिखितं मन्थानभैरवतन्त्रे सम्पूर्णं विद्यावाङ्मयम् अष्टादश विद्यास्थानानि तन्त्रागमादि स्थानानि निर्मथनाति निर्मथ्य निर्मथ्य मन्थानभैरवः त्रीणि अक्षराणि उद्धृतवान्। क्व लिखितम् इदानीं सहसा न स्फुरति, किन्तु मन्थानभैरवभट्टारकः त्रीणि अक्षराणि उद्धृतवान्। तेभ्यः एवमेव भवति त्रिशो गुणनं सकृत् त्रिशो गुणनं मूले विभुरिति नाना विभवन सामर्थ्यमुक्तं त्रिकोण संबंधान इति त्रैपुराभिप्रायम्। सामान्य शक्तित्रयात्मिकायाः सकृत त्रिशो गुणनशालिन्या इत्यर्थः। गुप्तमूर्तिः तर्ह्येव ये वाचां गुप्तमूर्ति ये गुप्तमूर्ति ये एकस्मिन् ये मातृका इत्यस्मिन् कन्न प्रत्ययः वर्तते किन्वा रामसलायिमावाद अविज्ञाते अज्ञाते अर्थे कश्चित् प्रत्ययः भवति। मातृकाभिः सर्वं ज्ञायते, किन्तु स्वतः मातृकाः दीक्षां विना न ज्ञायन्ते। तत्र कस्मिंश्चित् गुप्तमूर्ति, अत एव गुप्तमूर्ति इति अभिधानम्। त्रैपुराणाम् अत्यन्तगोप्यत्वं मुक्तं यद्वा त्रिकोणस्य रहस्यस्थानत्वात् तस्य तत् स्थायिनी मन्त्रदेवतापि गुप्ता भवति। अत्र यद्यपि अत्र उपरि मन्त्रदेवता मन्त्रयन्त्रदेवता इति एषामपि त्रिकं स्वीकृतम्। यतो हि प्रयोगक्रमदीपिका अनुष्ठानपरः ग्रन्थः वर्तते, तथैव अत्र मन्त्राणां देवतानां यन्त्राणामपि मन्त्रयन्त्रदेवता इति त्रिकस्य अपि अत्र स्वीकारः कृतः। यदा स्ववचने त्रिपुरोद्धाररूपे गूढस्वरूपा इत्यर्थः। लोपामुद्रा नाम निष्कीलविद्या त्रिपुरेयम् अभिप्रेता। अत्र त्रिपुरोद्धाररूपे गूढस्वरूपा। तो यद्वा गूढस्वरूपा ये भुवनेश्वरी श्लोके वर्तते। भुवनेश्वरी शतकं कदानीं पठितं शिवं मणिजी येषां वर्तते ये ये भुवनेश्वरी उपासकाः तत्र ऐंकारं त्रिसृषु बीजेषु अद्य नागता किम् त्रिसृषु बीजेषु अकारम् आरभ्य और झकार पर्यन्तं भवति वर्णानां वाग्भवे समाहारः भवति। छ झकारम् आरभ्य और क्षकार पर्यन्तानां वर्णाक्षराणां क्लींकारे समावेशः भवति। तदनन्तरं सवो भवति। एवमपि मातृकाणां तत्र पारायणविधानं वर्तते, किन्तु प्रायशः भुवनेश्वरी क्रमे एवं विधानं वर्तते। अत्र तु अस्मिन् केवलम् अकार स्वराणां षोडशस्वराणां तत्तत् लोपामुद्रा नाम निष्कीलविद्या त्रिपुरेयम् अभिप्रेता। त्रिपुरोद्धारः गूढस्वरूपः अष्टवर्गाणां स्वरेभ्यः क्रियते। स्वराणां प्रतिपदम् आरभ्य और अमावास्या पूर्णिमा पर्यन्तानां स्वराणां और प्रतिपदम् आरभ्य एकैकस्य गुणस्य वृद्धिक्रमेण तत्र न्यूनक्रमेण पंचचतु त्रि द्वि एक इति रीत्या अकारादिवर्णानां स्वराणां और चंद्रमसः कलानां तत्र समन्वयः क्रियते। अस्य नाम निष्कीलविद्या त्रिपुरेयम् अभिप्रेता। वक्षति च सरासार सर्वार्धचंद्र इत्यत्र सकाररूपिणी शक्तिरित्यादिः। अथवा तृतीयः अस्य
अर्थांतर ऊह त्रिपुरेयम् अभिप्रेयते कामः कामराजबीजम् इति वक्ष्यति च वागेश्वर्यादि वागेश्वर्यादि अग्रे किं लिखितं भवीये वागीश्वर्यादिस वागीश्वर्यादितयश्चय दत्तइत्यादि। न इत्यादि। अच्छा वागेश्वर्या यस्मिन् पीडीएफ इत्यस्मिन् समीचीनं नास्ति त्रितयतया वा वागेश्वर्याति मध्यमा बीजानि सर्वस्यापि इति शेषः अग्निर्वाग्भव इति अग्निर्वाग् भूत्वा श्रुतेरिति भावः अग्निर्वाग् भूत्वा मुखं प्राविशत् एवं श्रुति वर्तते। तो अनेन सर्वे मध्यमा बीजानि सर्वस्यापि अग्निर्वाग् भूत्वा मुखं प्राविशत् इति अनेन नादः नादप्रधानानि इति वक्ष्यति च अन्यत् अन्यत् उशीतकरः अन्यद्युषीतकरः तदा तां तारमित्याहुः ओम आत्मेति बहुश्रुताः सारः प्रणवपर्यायः भवति। तदा तां तारमित्याहुः ओम आत्मेति बहुश्रुताः तामेव शक्तिं ब्रुवते हरेरात्मेति चापरे। तो अत्र लिखितं भगवता भाष्यकारेण ओम आत्मेति अकारुकार मकारात्मक और हरेरात्मा नाम हकार रेफ आत्मा तो प्रणव रूपेण यद्वा हरिलेखा रूपेण हरिलेखा एव शक्ति प्रणव इति रूपेण इति प्रसिद्धं पुराणादिषु। त्रिर्गुणनम् अत्र त्रिगुणं कथं भवति आदिमादिमनादिं च। अच्छा त्रैपुराणां ततो नादो नादप्रधान इति वक्ष्यति च अन्यत् उषीतकरः अन्यद्दुषीतकरः वक्ष्यते अन्यद्दुषीतकरः अस्य अस्मिन् विवरणं न केवलम् अस्य केवलं प्रयोगक्रम दीर्घा एव आदिमादिमनादिं च इत्यादि तत्र गुणनयोगः त्रिगुणात्मकत्वम् अति अर्थान्तरऊहे स एव विभुः त्रिगुणात्मकः कथं भवति तत्र उपरि वागादिरूपेण द्वितीयः मंत्र देवता और मंत्र देवता तृतीयं किमासीत् यन्त्ररूपेण यंत्र मंत्र देवता इति त्रितयरूपेण स्वात्मानं विभजति और तृतीयम् आसीत् तृतीयं वर्तते आदिम आदिम अनादिम च इत्यादि आदिम आदिम अनादिम आदिम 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 अनादि आदि अनादि अनाम अच्छा वक्ष्यति च बीजत्रयतया आदिम आदिम आदिः अकारः मादिः मकारः और अनादिः तत्र अकारं विना। तो अत्र केषाञ्चित् मते उकारम् आरभ्य अनादिः उकारम् आरभ्य उकार मकार अकार तो तत्र दीर्घः भवति। तो उमा इत्यस्य इति भगवत्याः नाम अपि प्रणवः प्रणव एव भवति। आदिः अकारः और तत्र आदिमादिमनादिं च इत्यादि ये तृतीयः पर्यायः तृतीयः अर्थान्तरोः बीजत्रयतया विवक्षायां त्रिगुणवचनम्।
तदवान्तरवर्णभेदेन विवक्षायां तु यावत् तदवर्णं गुणनवृत्तिरित्येव बोद्धव्यम्। तो विवक्षायां तु केवलं गुणवृत्तिरित्येव बोद्धव्यम्, अर्थात् त्रिगुणं नाम एकः त्रिगुणी कृत्वा त्रि एव संख्या प्राप्यते। सर्वमन्त्रेषु सर्वदेवता स्वर्थान्तरेषु अपि समानमेतत्। तो एवमेव सर्वोत्तमवर्णेषु वर्णस्य कश्चित् ऋषिर्भवति, छन्दः भवति, यद्वा वर्णः भवति और देवता भवति, तो ये त्रिगुणात्मकत्वम् एवं भवति। तारशक्त्योरेकयोरपि त्रिगुणनं सप्तगुणनं च मूलोक्तम् एव उपपद्यते। मूले सप्तगुणितं यत् प्रोक्तं, त्रिगुणा सा त्रिदोषा सा त्रिवर्णा सा त्रयी च सा त्रिलोकाश्चा त्रिमूर्ति सा त्रिरेखा सा विशिष्यते। येषां तारणात् तारः शक्तिस्तद्धृतिशक्तितः। सा त्रिगुणा त्रिदोषा त्रिवर्णा त्रयी त्रिलोका त्रिमूर्तिः त्रिरेखा च विशिष्यते। त्रिकोणे रेखात्रयं भवति, दक्षभागे वामभागे पृष्ठभागे रेखात्रयं संयोज्य त्रिकोणं भवति। तो तदनन्तरं रेखात्रिमूर्तिः ब्रह्मा विष्णु और रुद्र इति मूर्तित्रयी, और त्रिलोका ऊर्ध्वस्व इति लोकत्रयं, त्रयी ऋग्यजुस्साम इति वेदत्रयी, त्रिवर्णा तत्र त्रिवर्णा भवति, ये अजामेकां लोहितशुक्लकृष्णां पफ्फी प्रजां सजमाना वरिष्ठां, तत्र लोहितशुक्र शुक्लकृष्ण इति वर्णत्रयी, त्रिवर्ण त्रिदोषा कफवातपित्तमयी, त्रिगुण सत्वरज तममयी। तो एवं एतेषां तारणात् तारः यत्किमपि त्रिकं वर्तते एभ्यः त्रिकात् तारयति, त्रिकात् तारणात् तारा भवति। त्रि धारणार्थं त्रि प्लवनार्थं धातुः वर्तते। तो यत्किमपि त्रिकात्मकं प्रपञ्चः विद्यते तस्मात् परं नेतुं भगवती तारारूपेण आविर्भवति। तो अतः केषाञ्चित् मते तारा एव तार इति तारणात् तारा। यदा चतुर्धा गुणिता सूक्ष्माधिष्ठानवाचिकी वाचिका जागृतादीनां कारणानां च साकला। त्रिः अत्र ये यत्र गायत्री अस्मिन्नपि पदानां ग्रहणं भवति। गायत्र्यस्य एकपदी द्विपदी त्रिपदी चतुष्पदी। गायत्र्यस्य एकपदी द्विपदी त्रिपदी, ये अस्य उपस्थानमन्त्रः किं भवति पंडितजी? जी स्वामी जी ने उपस्थानमन्त्रः गायत्र्यस्य एकपदी द्विपदी त्रिपदी चतुष्पद नहीं पद्य से नमस्ते दुर्याय दशदाय प्रौर से सावधो माम प्राप्त। तुरीयाय दर्शताय पदाय परोरसे सावधो मां प्रापत इति। तो अत्र एकपदी द्विपदी व्याख्याता, त्रिपदी इदानीं व्याख्याता। त्रिपदी इत्यस्य चतुःपञ्चार्थाः सन्ति। त्रिपदी चतुष्पदी। चतुष्पदी किम्? चतुष्पदी भवति यदा चतुर्था गुणिता सूक्ष्माधिष्ठानवाची, स्थूल सूक्ष्म पर और कारण, यद्वा ये नहीं, ये पूरा ज्ञवासी स्थूल सूक्ष्म कारण और व्यापकम व्यापिनी व्यापकम। जागृतादीनां जागृत स्वप्न सुषुप्ति तुरीय, येषां चतुर्णां समन्वयेन सा चतुष्पदी। अनिता गौरवमाय सलिलानि तक्षति एकपदी द्विपदी, एकपदी द्विपदी सा चतुष्पदी। तो तदपि यद्यपि तत्तदाकारापत्तिं मात्रं यः विवक्षितं, तथापि मंत्रविद्धि मंत्र सिद्धि संभवाद तदुद्धारा अविरोध इति उद्धार ग्रहणम। कस्य? गुप्त गूढ़मूर्ते। गूढ़मूर्तिरित्यत्र ब्रह्मादि मूर्तगूढ़त्वं रहस्यत्वं उपदेश लभ्यत्वं तेनेह कामाग्नि नादात्मना
नादात्मनाम् उपदेश एव योग इति सूचितम्। अत्र ब्रह्मादिमूर्तगूढत्वं रहस्यत्वम् उपदेशलब्धत्वं ब्रह्मादीनां गूढत्वं स्वयं वर्तते, तेभ्यः यः उपदेशः प्राप्यते रहस्यत्वम् उपदेशलभ्यत्वं तेन इह कामाः निल काम अग्नि नादात्मनाम् उपदेशत एव योग इति सूचितम्। येषाम् उपदेश एव योगः भवति इति सूचितं। तदाह हम हरिहरेत्येवं सिद्धं भवति मंत्रत्रयेपि वा बिन्दुयोगस्य। हरिहरमन्त्रयोर्हकारः व्यञ्जनमात्रं विक्ष्यति। हरिहरमन्त्रः मूलम् ओमात्मेति हरे हरे हरेवात्मेति च मन्त्रस्वरूपकथनम्। हरिहरमन्त्रः हरिहरमन्त्रस्य उद्धारः हकारो रेफमात्रे च बिन्दुनादौ तथैव च शक्तिशान्तौ च सम्पृक्ता शक्तिर्भेदाक्ष सत्त्वतः। एक प्रकारः, द्वितीय प्रकारः, तृतीय प्रकारः, इदानीं चतुर्धा विभक्तिः यदा चतुर्धा गुणिता सूक्ष्मादिस्थानवाचिकी वाचिका जागृतादीनां कारणानां च या तदा सा यदा पंचगुणिता पंच विभेदिनी पंचानाम् अक्षराणां च वर्णानां मरुदां तथा तो सा एव कुंडलिनी भगवती पंचगुणिता भवति। पंचगुणिता पंचेति पंचविंशति तत्त्वादिकम् उक्तम्। अत्र यदा सा पंचगुणिता पंच विभेदिनी पंचाकृतिः तत्र किं भवति पंच भवति पंचविंशति तत्त्वात्मिका पुरुषम् आहत्य पंचविंशात्मकं तत्त्वं भवति। पंचानाम् अक्षराणां च वर्णानां मरुतां तथा पंचानाम् अक्षराणां मन्ये यत्र पंचाक्षराणि भवन्ति शैवपञ्चाक्षरं यद्वा प्रणवस्य पंचमात्रा अकार उकार मकार नाद बिंदु इति पंचाक्षराणि मन्यन्ते, पंचमात्राः मन्यन्ते। शैवपक्षे तत्पुरुषेशान् वामदेव सद्योजात घोर एतेषां भवति पंचब्रह्ममन्त्राणां स्थूलप्रणव इति नाम। तदनन्तरं सूक्ष्मप्रणवः भवति नकार मकार शिकार वाकार यकार इति पंचाक्षराणि और सूक्ष्मतम प्रणवः भवति सूक्ष्मतमः मन्त्रः भवति अकार उकार मकार नाद बिंदु बिंदुनादः। तो एवं पंचगुणितः वर्णानां मरुतः। पंचानाम् अक्षराणां चेति भेदेन इति सर्वत्र अनुग्रहः। शैव पंचाक्षर पंच ब्रह्मादीनि पंचाक्षरपदेन गृहीतानि। पंचाक्षरपदेन पंच ब्रह्मादीनि पंच ब्रह्म मंत्रः मकुटागमादौ शैव सिद्धान्ते तत् भिन्नं भवति। तत्र अकार हकार इत्यादीनां पंच ब्रह्म मंत्राः पृथक् सन्ति, किन्तु वैदिक आर्षपक्षे तैत्तिरीय आरण्यके तु तत्पुरुष ईशान वामदेव सत्योजात अघोर एतेषामेव पंच ब्रह्म इति पर्यायः भवति। तत् सर्वत्र न स्वीक्रियते। पंचब्रह्म शैव पंचाक्षर तत्र पंचाक्षर मंत्र पंचब्रह्मादीनि पंचाक्षरपदेन गृहीतानि। तदा पंचाक्षरपदेन गृहीतानि तदा यदा नादपर्यन्तानां प्रणवांशानां ग्रहणम्। तो एवं स्थूलं भवति पंचब्रह्ममन्त्रः, सूक्ष्म भवति पंचाक्षर शैव पंचाक्षराणि शैवमन्त्रस्य और सूक्ष्मतमं भवति अकार उकार मकार बिंदुः नादश्च। तो यद्वा नादपर्यन्तानां प्रणवशक्त्यांशानां ग्रहणम्। अत्र यद्वा इत्यनेन यस्य यादृशोऽधिकारः ये स्थूल बाह्य अर्चादौ ये निरताः भवन्ति तेभ्यः पंचब्रह्ममन्त्राः शिवस्य पंच
पंचवक्त्रं त्रिनेत्रं ये वर्तते ध्यानं। किं ध्यानं किं वर्तते? ध्याये नित्यं महेशं। रजदिगरिनिवं चारुचन्द्रावतं संरत्नाकल्पोज्ज्वलाङ्गं प्रस्मरिवराभीति हस्तं प्रसन्नं पद्मासीनं समन्तात् ततमर्गणैर्व्याघ्रकृतिं प्रसानं विश्वाद्यं विश्ववन्त्यं निखिलवैरं पञ्चवक्त्रम् पंचवक्त्रं त्रिनेत्रम्। अत्र पंचवक्त्रं ये स्थूलं मूर्तं रूपं ध्यायन्ति तेषां पंचवक्त्र इति रूपेण तेभ्यः आराध्यते। तेभ्यः सूक्ष्मतया वहन्ति पञ्चाक्षररूपेण अकार नकार मकार शिकार वाकार यकार इति पञ्चाक्षररूपेण ध्यायन्ति। तेभ्योऽपि ये उत्तमाधिकारिणः तेभ्यः अकार उकार मकार नाद बिन्दुनाद पर्यन्तानां प्रणवशक्त्यांशानां ग्रहणं। तो यद्वा इति अत्र वैकल्पिकं नास्ति, तत्र अधिकारतारतम्येन एवं भवति। वर्ण मरुदादीनां पञ्चाक्षरवाच्यतया वा ग्रहणं द्वितीय अत्र वैकल्पिकेन अत्र भवति। वर्णानां पंचवर्णानां मरुदादीनां प्राणपान समानानां पंचाक्षरवाच्यतया ग्रहणं। वीरशैव सिद्धान्ते किं भवति? वीरशैवे ये ये लिङ्गादीनि धारयन्ति तेषां मते प्राणलिङ्गः भवति। प्राणलिङ्गस्य आराधना क्रियते। तर्ह्येभ्यः कण्ठे शिवलिङ्गं निबध्यते। तत्र प्राणपान समान इत्येतेषाम् एव तत्र अर्चना क्रियते, भावना वा क्रियते। तो येषां पंच प्राणानां पंच त्वगादिषड्धातूनां पंचाक्षरवाच्यतया ग्रहणं भवति। यत उक्तम मुक्त विद्यार्थरूपाणि उक्त विद्यायाः एकाक्षर द्व्यक्षर त्र्यक्षर चतुरक्षर पंचाक्षर इत्यादि क्रमेण विद्याया अर्थानि यत् प्रोक्तानि तदा कोशोर्मि समरस कोश ऊर्मि रसभेदिनी इति अन्वयः। तो षडात्मको अर्थः अस्य मंत्रस्य। कस्य मंत्रस्य? या कुंडलिनी शक्ति विभोः कुंडलिनी शक्ति त्रिगुणात्मिका भूत्वा या प्रसरोन्मेष दशायां प्रसरति सा एव त्रिगुणात्मिका चतुर्गुणात्मिका पंचगुणात्मिका भूत्वा एवं विधा भवति। इदानीं षड्विधा सा भगवत् सा मंत्रः षड्विधः किं भवति? यदुक्तं विद्यार्थरूपाणि तदा कोश षट्कोश ऊर्मि षट्कोश इति पदेन अस्ति असृग्त्वक मेदः मेदा अस्ति मज्जा शुक्ल शुक्ल ओजः एतानाहत्य षट्कोश षट्कोशिकं षट्कोशः इति स्थूलशरीरं मन्यते। ऊर्मयः क्षुधा पिपासा जरा मृत्युः और किं भवति? शीतोष्ण षडूर्मिः और एष रस मधुराम्ललवणतिक्तकटुकषाय इति षडरसभेदिनी इति अन्वयः। अत्र षडरस इत्यनेन अन्येषामपि तेषां यद्यपि तत्र मम्मटे काव्यशास्त्रे न स्वीकृतं, तो रस इति पदेन मधुराम्ललवणतिक्तकटुकषाय एतेषामेव ग्रहणं स्यात्। त्वगादि षड्धातवः षट्कोशाः बुभुक्षा पिपासादयः षडूर्मयाः षडक्षरादय इह मन्त्राः। तो इदा अग्रे सप्त इति अस्य सप्तविधः परिणामः सप्तविधः प्रसरः श्वः ध्येष्यामः। किञ्चित् शिवार्गमणिदीपिका अवलोक्यते। मान्त्रवर्णिकमेव च गीयते। शिवमणि जी सन्ति? त्रिपाठी जी? ओ त्रिपाठी जी स्वामीचरणः अस्मि स्वामीचरणः यत्र अपलोड क्रियताम्। जी।
असं नवीन ते की उद्घाट्य आणि स्वामी शरण तो मांद्रवर्णिकम अतो जीव पक्ष एव समीचीनः जीव पक्ष जीव पक्ष समीचीनम् आनंदमया अत्र मयः प्रत्ययः प्राचुर्यार्थं जीव एव समीचीनं तत्र यद्यपि निरस्ताः जीवपक्षे जीवस्य रागस्य सुखित्व दुःखित्व कर्तृत्व भोक्तृत्व संसारित्व इत्यादि दशायां निक्षिप्तस्य जीवस्य आनन्दे कियत् प्राचुर्यम् ये शोभनं वर्तते या युक्तिः तर्कः अतीव समीचीनः किन्तु तत्र यस्य जीवविषये दुराग्रहः तेन प्रोक्तं यत् जीव एव तो जीव एव इति जीव ब्रह्मणो अन्य एवम् इति गम्यते आनन्दप्रचुरः परमेश्वरः आनन्दमय इति उक्तेपि ब्रह्मणो अन्य एव अयं गम्यते ब्रह्मपुच्छं प्रतिष्ठा इति ब्रह्माधारत्वेन अस्य अवगमात् परमेश्वराद् अन्यत्वाङ्गीकारे ब्रह्मणो अवस्था अस्वातन्त्र्यात् भेदकारणत्वादि असम्भवः ये भागवतस्य मंगलाचरणेऽपि अस्य जीवत्वं निरस्यति निरस्तम् अनेन किं श्रीधरस्वामिना जी स्वामी शरण कथं निरस्तम् अन्वयाद् इतरतश्च अर्थेषु अभिज्ञः स्वराट् द्विभिः अर्थेषु अभिज्ञतया जीवः तादृशः भवितुं न शक्नोति अल्पज्ञत्वात् अणुत्वात् अर्थेषु अभिज्ञः स्वराट् ये स्वराट् स्वस्मिन् राजति इति स्वराट् तज्जीवः न भवति तथा जी स्वामी शरण जीवे पारतन्त्र्यं भवति असे जीवस्य अमुख्यत्वम् और जगज्जन्मादि हेतुत्वं व्यावर्तनाय श्रीधरस्वामिना जन्मान्त्यस्येता इत्यस्य एवं विधो अर्थः अतो जीवपक्ष एव समीचीन इत्यतः मान्त्रवर्णिकमेव च गीयते यत् सत्यं ज्ञानमनन्तं ब्रह्म इति मन्त्रवर्णोदितं ब्रह्म तदेव अन्यो अन्तर आत्मा आनन्दमय इति आनन्दप्रचुरतया आनन्दमय इति गीयते अत्र किं भवति अन्यतरस्मात् समन्वीयते अस्य सत्यं ज्ञानमनन्तं ब्रह्म इति मन्त्रे यत् यः ब्रह्म प्रोक्तः अर्थात् सत्यं ज्ञानमनन्तं ब्रह्म भवति स्वरूपलक्षणं तटस्थलक्षणः भवति यतो वा इमानि भूतानि जायन्ते तो तदेव ब्रह्मान्योऽन्तर आत्मा आनन्दमय इति आनन्दप्रचुरतया आनन्दमय इति गीयते न तु जीवः ब्रह्मपुच्छं प्रतिष्ठा इति ब्रह्मशब्दः प्रणववाचकः तस्य परमेश्वरवाचकत्वाद् आधारत्वम् अस्मिन् ब्रह्मपुच्छं प्रतिष्ठा इत्यस्मिन् ब्रह्म ये परब्रह्म न भवति ब्रह्मपुच्छं प्रतिष्ठा विज्ञानं विज्ञानं विज्ञानमात्मा ब्रह्मपुच्छं प्रतिष्ठा या विज्ञान तत्र उच्च प्रतिष्ठा इत्यादिकं तत् तत् केवलं ब्रह्मधर्मस्वभावात् एवं भवति इति आनन्दस्य ब्रह्मत्वव्यपदेशस्तु ब्रह्मधर्मत्वेन तदभेदात् सकलभूतप्रकृतित्वेन विप्रीयते अविधीयते तत्र आनन्दो किञ्चित् के यदि यावत् तस्य भाष्यं स्पष्टं नास्ति तर्हि स्युवार्गमणिदीपिका स्पष्टं न भविष्यति अत एव स एको ब्रह्मण आनन्द इति ब्रह्माश्रितत्वेन अवगम्यते पुनरेष एव आनन्दो ब्रह्म इति व्यजानात् आनन्दात् एव भूतानि जायन्ते इत्यादिना सकलभूतप्रकृतित्वेन विधीयते तत्र आनन्दो ब्रह्म इति आनन्दस्य ब्रह्मत्वव्यपदेशस्तु ब्रह्मधर्मत्वेन तदभेदात् तैषा भार्गवी वारुणी विद्या परमेव्योऽन् प्रतिष्ठता इति ब्रह्मधर्मस्वरूपे
परमानंदरूपे प्रपंचप्रतितौ ब्रह्मशक्तिपर्याये चिदात्मनि परमे व्योमनि वारुणी विद्या समाप्ता इत्युच्यते। चिदात्मनि ये वारुणी विद्या भृगुरः वै वारुणिः पितरम् उपससार अधीवहो ब्रह्म इत्यादि आरभ्य आसमन्तात् अस्य नाम भवति वारुणी विद्या। वारुणी विद्या समाप्ता इत्युच्यते। तदोद्धरपस्वभावः प्रकृत्यात्मा परमाकाशरूपा परमशक्तिः आनन्दमय इति उच्यते। तद्धर्मित्वेन प्रतिष्ठा इत्युच्यते परं ब्रह्म। विज्ञानम् आनन्दं तनुपे न अत्र केचिदाहुः। अत्र केचिदाहुः को वर्तते? अत्र केचिदाहुः परमाकाशरूपः प्रकृत्यात्मा आनन्दमय इति श्रूयते। न विश्वादिकं निमित्तं परं ब्रह्म यत् सत्यं ज्ञानमनन्तं ब्रह्म इत्युच्यते। तस्माद्वा एतस्मादात्मन आकाशसम्भूतः इति आकाशादिप्रपञ्चप्रकृतित्वेन श्रुत आनन्दमयः परमाकाशः। परमाकाशरूपत्वमस्य यदेष आकाश आनन्दो न स्यात् इत्यतो अवगम्यते। ब्रह्मपुच्छं प्रतिष्ठा इति ब्रह्म आनन्दाकाशस्य आधारत्वेन अवगम्यते। मम ध्वनि आयाति स्वामिचरणः? ब्रह्म आनन्दाकाशस्य आधारत्वेन अवगम्यते। अत एव स एको ब्रह्मण आनन्द इति ब्रह्माश्रितत्वेन अवगम्यते। पुनर्गेष एव आनन्दो ब्रह्म इति व्यजानात्। आनन्दात् एव खल्यमानि भूतानि जायन्ते इत्यादिना सकलभूतप्रकृतित्वेन अविधीयते। तत्र आनन्दो ब्रह्म इति आनन्दस्य ब्रह्मत्वव्यपदेशस्तु ब्रह्मधर्मत्वेन तदभेदात्। आनन्दो ब्रह्म इति आनन्दस्य ब्रह्मव्यपदेशः कथं भवति? ब्रह्मधर्मत्वेन तदभेदात्। इतः पर्यन्तं परमे व्योम्नि वारुणी विद्या समाप्ता इत्युच्यते। इदानीं शिवार्कमणिदीपिका पठ्यते। ब्रह्मविदाप्नोति परं ब्राह्मणस्य ब्रह्मविषयपरमोपक्रमत्वेऽपि तत्र ब्रह्मविदो अपि उत्क्रान्तत्वात् तस्माद्वा एतस्मादिति कारणवाक्यं तद्विषयम् एव। अस्य अभिप्रायः किं? यत् तत्र मूले यत् लिखितम् आनन्दो ब्रह्म ब्रह्मपुच्छं प्रतिष्ठा, तत्र सर्वं ब्रह्मशब्दस्य समानधर्मत्वात् तत्र ब्रह्म एव अपेक्षते, न ब्रह्म एव अभिप्रेतं न तु अन्यत्। तो अत्र केचन केचिदाहुः परमाकाशरूपः प्रकृत्यानन्दात्मा आनन्दमय इति श्रूयते। यस्मिन् तथा च तत्समानविषयम् आनन्दमयवाक्यम् अपि तद्विषयम् इति शङ्कासमाधानलाभार्थं सूत्रे ब्राह्मणम् अतिलङ्घ्य मन्तो गृहीतः। ब्राह्मणस्य विषयपरम उपक्रमत्वम्। आनन्दं ब्रह्मणो विद्वान् न विभेदिन ब्राह्मणस्य। टीका पठ्यते शिवार्कमणिदीपिका। जी। उपरि अस्मादुपरि इतः किञ्चित् मान्त्रवर्णिकमेव च गीयते इत्यस्मादग्रे। केवलम् आनन्दमयस्य जीवत्वनिरासाय मान्त्रवर्णिकमेव च गीयते इत्यस्य अस्य सूत्रस्य प्रवृत्तिर्भवति। जी। ब्रह्मविदाप्नोति परम् इति ब्राह्मणस्य ब्रह्मविषय परमोपक्रमत्वेऽपि तत्र ब्रह्मविदोऽपि
उपक्रान्तत्वात् तस्माद्वा एतस्माद् इति अ, कारण कारणवाक्यं तद्विषयम् एव लोकप्रसिद्धग्रहणार्थत्वाद् एतस्मादित्यधिको द्वा एतस्मात् आत्मन आकाशः सम्भूतः तत्र भङ्ग्या जी ब्रह्मात्मनोरभेदः अभेदश्च स्थाप्यते एकचित् तत्र शब्दस्य भावात् ब्रह्मशब्दस्तु न तस्माद् वा एतस्मात् ब्रह्मणः सकाशात् एकस्मात् आत्मनः आकाशः सम्भूतः इति लिखितम् आत्मनः आकाशः सम्भूतः इति लिखितम् अत्र याचितमण्डनन्यायेन ब्रह्मपदम् अन्यत्र अस्मादाहरित्य जीव ब्रह्मात्मनोरैक्यम् उद्दिश्य ब्रह्मणा एव आकाशादीनाम् उत्पत्ति वा इति ये एकान्ततः अजातवादं ये अनिर्विण्णाः निर्विण्णानां तु ये पञ्चभूतेषु शब्दस्वरूपरसगन्धादिषु ये न प्रसक्ताः यत्र प्रपञ्चे अत्यन्तमिथ्या बुद्धिवान् सः तेषां कृते नास्ति क्वचिदपि प्रपञ्चस्य ब्रह्म एव नित्यं तद्व्यतिरिक्तं सर्वं मिथ्या कृतकं नश्वरम् आरोपितागारः ब्रह्मणि एव सर्वम् आरोपितं किन्तु वा इति पदेन येषां प्रपञ्चे सत्यत्वबुद्धिः एकान्ततः न वीता ये ब्रह्मणि ये ब्रह्मप्रतियोगित्वेन प्रपञ्चस्य असद्भावम् अधिगन्तुं न शक्नोति तेषां कृते वा इति वैकल्पिकेन श्रुतिः प्रवीति तस्माद् वा एतस्माद् आत्मन आकाशः सम्भूतः जी तो तथा च अत्रापि उदाहरितं तत्रापि ब्रह्मविदो अपि उत्क्रान्तत्वात् तस्माद् वा एतस्माद् इति कारणवाक्यं तद्विषयम् एव यद्यपि तत्र आत्मविषयम् इति तु अर्थक्रमः पाठक्रमे आत्मविषयः वर्तते तथापि उभयोरभेदविपेक्षया एतस्मात् इति कारणवाक्यं तद्विषयम् अर्थात् ब्रह्मविषयम् एव अग्रे लोकप्रसिद्धग्रहणार्थत्वात् लोकप्रसिद्धग्रहणार्थत्वाद् एतस्माद् इत्यधिकोपादानस्य तथा च तत्समानविषयम् आनन्दमयवाक्यम् अपि तद्विषयम् इति शङ्कासमाधानलाभार्थे सूत्रे ब्राह्मणम् अतिलङ्घ्य मन्त्रो गृहीतः तत्र कथं ब्राह्मणोक्तम् अतिलङ्घ्य मन्त्रोक्तविषयत्वम् आनन्दमयवाक्यस्य कुतश्च मन्त्रोक्तविषयत्वेपि ब्रह्मविषयत्वं न तु ब्रह्मविद्विषयत्वं मन्त्रेपि हि उभयोः उपादानम् अविशिष्टम् इत्याकाङ्क्षायां सूत्रगतं मान्त्रवार्णिकपद नपुंसकलिङ्गावधारण सूचित आविष्करणाय मन्त्रोपन्यासपुरस्सरं सूत्रं व्याचष्टे यत् सत्यं ज्ञानमिति अयमाशयः स्पष्टं जातम् न स्वामिचरण अच्छा ब्रह्म विषयपरत्वं न तु ब्रह्म विद विषयपरत्वं जी तत्र ब्रह्मविदाप्नोति परं तत्र ब्रह्मविद परमम् आप्नोति अस्मिन्नपि यत् ब्रह्म तस्माद् वा एतस्मात् कारणवाक्यम् अपि ब्रह्म न तद्विषयम् इति ब्रह्मविदो अभ्युपक्रान्तत्वात् तस्माद् वा एतस्मात् इति कारणवाक्यं तद्विषयमेव ब्रह्मविषयम् एव ब्रह्मविषयम् एव न तु ब्रह्मविद्विषयम् जी न तु ब्रह्मविद्विषयत्वं मन्त्रेऽपि उभयोरुपादानम् अविशिष्टम् इति आकाङ्क्षायां सूत्रमात्र तत्र ब्रह्मविदाप्नोति परम् तत् ब्रह्मविदाप्नोति परम् इत्यादि आनन्दवल्ल्याम् अग्रे वक्ष्यति तो पुरा तु प्रतिज्ञामात्रं न तु ब्रह्मविद्विषयत्वं मन्त्रेऽपि उभयोरुपादानम् अविशिष्टम् जी तत्र मन्त्रे ब्रह्मविषयं वा ब्रह्मविद्विषयं वा इति स्पष्टम् इति न अविशिष्टम् जी इति विशिष्य न प्रोक्तम् इति आकाङ्क्षायां सूत्रगतं मान्त्रवर्णिकपद नपुंसकं मान्त्रवर्णिकं
एव च गीयते मान्त्रवर्णिकम् एव च गीयते वर्णिकं मान्त्रवर्णिकम् अत्र नपुंसकान्तं वर्तते जी मन्त्रेभ्यः वर्णेभ्यः मन्त्रवर्णेभ्यः यत् यत् प्रतिपाद्यते तत् नपुंसकान्तम् नपुंसकलिङ्गावधारणसूचित समाधान आविष्करणाय मंत्रोपन्यास पुरस्सरं सूत्रं याचष्टे यत् सत्संज्ञानमनन्तम् अयमाशयः अग्रे पठ्यते अयमाशयः ब्रह्मविदाप्नोति परम् इति आनन्दवल्ल्यां प्रतिपाद्यस्य कृष्णस्य अपि अर्थस्य संग्राहकं सूत्रम्। तत्र किं तद्ब्रह्म कथं च तद्वेदनं किञ्च तद्वेदनप्राप्यं परमोत्कृष्टं परम् इत्याकाङ्क्षायां तत्त्रितयं स्पष्टीकर्तुं तदेशाभ्युक्ते इति ब्रह्मणो ब्राह्मणोक्त ब्राह्मणोक्त अर्थप्रतिपादकत्वेन अवतारणपुरस्सरं तदनु तद अनुव्याख्यानरूप सत्यं ज्ञानमिति मंत्र आम्नातः। तत्रापि एवम् आकाङ्क्षा उदेति कथं ब्रह्मणस्त्रिविधपरिच्छेदराहित्यरूपम् आनन्त्यम् अपरिच्छिन्नं ब्रह्म च कस्यां गुहायां त्रिविध परिच्छेदः किम् किं तत्र किं देशतः कालतः वस्तुतः वस्तुतः जी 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 समझ कितः जी समझ देशतः वस्तुतः कालतः त्रिविध परिच्छेदराहित्यम् कथं ब्रह्मणस्त्रिविधपरिच्छेदराहित्यरूपम् आनन्त्यम् अपरिच्छिन्नं ब्रह्म च कस्यां गुहायां निहितं वेद्यं कथं च तद्वेद तद् तद्वेद तद्वेदनेन युगपद्ब्रह्मादिस्तम्भपर्यन्तं प्राणिनिकाय व्यवस्थितसकलकामरूपोत्कृष्टफल फलावाप्तिरिति। ज्ञेयते ततः तदानन्त्याद्यु आनन्त्यादि आनन्त अतः तदानन्ताद्य उपपादनार्थं व्याख्यानरूपो अनुवाकशेषः। तत्र प्रथमम् औचित्याद् आनन्त्योपपादनार्थत्वं कारणवाक्यस्य युक्तमिति तस्माद् एतस्माद् इति पदद्वयं व्यवहित अव्यवहित ब्राह्मण मंत्रवाक्य प्रकृत परामर्शितयोपपादनीयम् आनन्त्यं सोकामयते इत्यादि कारणवाक्येन उपपाद्यते। तत्र बहुभवनसंकल्पादेः तदुपपादकस्य वर्णनाद् इति चेत् तेनापि हि आनन्दमयवाक्यं समानविषयमेव स इति पुल्लिङ्गेन प्रकृतस्य आनन्दमयस्य पराम्परा। तथा च मान्त्रवारणिक ब्रह्मानन्त्यप्रतिपादनार्थकारणवाक्यसमानविषयत्वेनापि तदानन्दमयवाक्यस्य मान्त्रवर्णिकब्रह्मविषयत्वं तथापि अनिवार्यम्। तस्माद्वा एतस्माद् इत्यादि वाक्यप्रतिपन्नस्य कारणस्य आत्मनः सर्वान्तरत्वेन निर्दिधारयिषया प्रावृत्तस्य तस्य ब्रह्मविषयत्वे च तस्माद्वा एतस्माद् इत्यादिरपि तद्विषयत्वम् आपतद् अनिवार्यम्। तद्विषयत्वे च यद आनन्त्यं प्रतिज्ञाय श्रुतिः तत्सिद्धये जगौ तत्कार्यत्वं प्रपञ्चस्य तद्ब्रह्म ब्रह्मेत्यवधारये इति आप्तोक्तरीत्या तदपि कारणवाक्यं ब्रह्मानन्त्योपपादनार्थमेव पर्यवस्यति इति दूरं गत्वापि तस्माद् एतस्माद् इति पदद्वयम् उक्तविधयैवोपपादनीयम् उपपादनीयम् इति यद् मुख्यं तु पदद्वयोः उक्तरीत्या एव उपपादनं सम्भवति दूरं गत्वापि यद्यपि अन्यत्रस्मात् तस्माद्वा यदानन्त्यं प्रतिज्ञाय तत्र आनन्त्यश्रुतिः कारणश्रुतिः तत् बहुविधानि शास्त्रप्रमाणानि सम्पाद्य इत्येवस्य दूरं गत्वा इत्यस्य अर्थः।
दूरं गत्वापि तस्मात् एतस्मात् इति पदद्वयम् तस्माद्वा एतस्मात् ई पदद्वयम् उक्तविधया एव उपपादनीयम् नो चेत् बहु अकस्मात् वा एतस् आत्मनः आकाशः सम्भूतः तत्र आत्मा आत्मा पृथक् भविष्यति जी और यदि मुख्यं प्रतिपाद्यं ब्रह्म तत् पृथक् भविष्यति ब्रह्मात्मनोरैक्यं न सेत्स्यति तो एवं दूरं गत्वापि तस्मात् इति पदद्वयम् उक्तविधया एव उपपादनीयम् इति ननु एवमपि ब्रह्मपुच्छं प्रतिष्ठा इति प्रतिष्ठारूपब्रह्मान्वयत्वप्रतीतेः गतिर्न सिद्धा इत्याशङ्क्याः तो दूरं गत्वापि यदि भवता पदद्वयोः उक्तविधया यदि उपपादनीयम् उपपादितम् आनन्त्यं च एवं विधया उपपादितं तथापि ब्रह्मपुच्छं प्रतिष्ठा इति प्रतिष्ठारूपब्रह्मस्य ब्रह्मान्यत्वप्रतीतेः गतिः न सिद्ध्यति ब्रह्मपुच्छं प्रतिष्ठा इत्यस्मिन् ब्रह्म प्रोक्तं ब्रह्म कश्चित् भिन्नं भवति और आनन्दं ब्रह्म इति व्यजानात् तत्र ब्रह्म अत्र ब्रह्म इति पृथक् भवति आनन्दं ब्रह्म इति पृथक् भवति हाँ जी तो एवं कार्यं तु न सिद्धम् जी अन्यत्तु प्रतीतेः गतिः न सिद्धा इत्याशङ्क्याः ब्रह्मपुच्छम् उपक्रमगतब्रह्मपदानुसारेण आनन्दमयस्य ब्रह्मत्वसिद्धौ उपसंहारे ततो अन्यत्र प्रयुक्तं ब्रह्मपदं ब्रह्मवाचकतया प्रतिष्ठाप्यत्व निर्देशयोगे प्रणवे वर्तनीयम् इति भावः उपक्रमे ब्रह्म किं वर्तते अस्य उदे अधिः भगवो ब्रह्म जी अत्र उपसदनवाक्येऽपि ब्रह्म अधिः भगवो ब्रह्म ब्रह्म द्वितीयम् आनन्दं ब्रह्मणो विद्वान् किं वर्तते अन्तरालेऽपि ब्रह्म इति अभ्यासः उपक्रम उपसंहारयोः ऐक्यम् अनिवार्यम् जी उपसंहारे किं वर्तते ब्रह्मपुच्छं प्रतिष्ठा तो अत्र न ब्रह्मपुच्छं प्रतिष्ठा इति तु अन्तराले उपक्रमगतब्रह्मपदानुसारेण आनन्दमयस्य ब्रह्मत्वसिद्धौ आनन्दं ब्रह्म व्यजानात् आनन्दं ब्रह्मणो विद्वान् न विभेति कुतश्चन औष्णुते सर्वान् कामान् सा ब्रह्मणा विपश्चिता इति तो अत्र उपक्रमे उपसंहारे यद्ब्रह्मपदं प्रयुक्तं तस्य ब्रह्मवाचकतया अन्तराले यः ब्रह्मपदं यदा ब्रह्मपुच्छं प्रतिष्ठा ब्रह्मशरीरं तद्वर्तते न वा ब्रह्मशरीरं जी आनन्दनि ब्रह्मशरीर आनन्दशरीरं तु तत्र ब्रह्मपदस्य निर्देशयोगे प्रणवे वर्तनीयत्वम् इति भावः तो एकः भवति अभिधेयः अन्तर्वर्ती उपक्रमोपसंहारयोः संहारयोः ब्रह्मपरत्वं तत्र ब्रह्म एव भवति अन्तर्वर्ती यथा ब्रह्मपुच्छं प्रतिष्ठा आनन्दं ब्रह्मेति व्यजानात् और प्राणो अन्नं ब्रह्मेति व्यजानात् तत्र यत् ब्रह्म यत्पदं वर्तते तस्य ब्रह्मवाचकः प्रणवः इत्यस्मिन् अर्थे यदि एवं विधो अर्थः क्रियते तर्हि सुष्ठु समन्वयः जायते जी केवलं समीकरणः प्रणवे वर्तनीयमिति भावः प्रणवे तस्य वाचके प्रणवः वाचकः वाचकः और वाच्यः ब्रह्म वाच्य अभिधानाविधेययोः अविनाभावात् तत्र यदि अन्तर्वर्ति न उपक्रम उपसंहार अन्तर्वर्ति उपक्रमे ब्रह्मपदम् उपसंहारे ब्रह्मपदं तु ब्रह्मपरम् एव तदन्तरवर्ति ब्रह्मपुच्छं प्रतिष्ठा इत्यादिषु यत् पदम् आगच्छति तस्य भवति वाच्यत्वेन तस्य प्रणवे वर्तनीयत्वम् इति भावः जी ये सर्वेभ्यः न स्वीक्रियते अत्र केचन पत्यवस्थिताः अत्र केचित् इति तेषाम् आशयः यथा सत्यज्ञानमयेति मन्त्रे व्याख्यातव्येषु आनन्द्यं कारणवाक्यैः उपपाद्यते सत्यं ज्ञानमनन्तं ब्रह्म तत्र अनन्त्यं
यद्वर्तते तस्मिन् पदे तत्र व्याख्यातव्येषु आनन्त्यं कारणवाक्ये उपपाद्यते। जी। तथा कोशचतुष्टयरूपा यदवच्छिन्नस्य ब्रह्मणो गुह अन्नमयादिवाक्यैः प्रदर्श्यते। ये गुह यो वेद निहितं गुहायां सत्यं ज्ञानमनन्तं ब्रह्म यो वेद निहितं गुहायां सोष्णुते सर्वान् कामान् स ब्रह्मणा विवश्यता। अस्मिन् गुह अन्नमयादिवाक्यैः तद् अवच्छिन्नस्य ब्रह्मणः तत् कोशचतुष्टयरूप तदवच्छिन्नस्य ब्रह्मणः गुहा अन्नमयादिवाक्यैः प्रदर्श्यते। जी। तदैव सर्वकामाप्तिरूपं फलम् मीमांसया स्फुटीक्रियते। सर्वकामाप्तिरूपं फलम् अत्र प्रायशः सोऽश्नुते सर्वान् कामान् सा ब्रह्मणा विपश्यते। तत्र काम स्विच्चन्दनवनितादिकामान् न श्नुते, किन्तु सर्वान् कामान् एकमुष्टम् एव यत् एकमानुष्यम् आनन्दं मानुषम् आनन्दम् आरभ्य प्रजापतिपर्यन्तानाम् आनन्दानां तत्र अवसानं भवति। कथं भवति अवसानम्? आपूर्यमाणमचलप्रतिष्ठम् समुद्रमापः प्रविशन्ति तद्वत् कामाः यं प्रविशन्ति सर्वे सतात् वाप्नोति न कामकाम। कामकामी। तादृशम् आनन्दं सो अश्नुते ब्रह्मणा सह विपश्चितः यः आनन्द ब्रह्मणः आनन्दं जानाति यद्वा आनन्द एव ब्रह्म इति जानाति स ब्रह्मणा सह अर्थात् सर्वकामावसायिता। भागवतस्य 11मे स्कन्धे सर्वकामाप्तिरूपम् अस्य एव नाम सर्वकामावसायिता सिद्धिः वर्तते। श्रीचक्रस्य अपि दशमे अन्तर्दशारे सर्वकामसिद्धिः वर्तते। तत्र सर्वकामसिद्धिः इति अनेन सर्वकामनानाम् अवसानसिद्धिः। ये क्षुल्लकानां कामानां प्राप्तिः तत्र न भवति, सर्वेषाम् एव कामानाम् एकमुष्टम् एव यत्र अवसानं भवति सर्वकामावसायिता सा सिद्धिः। तादृशम् आनन्दं ब्रह्मणा सह अश्नुते इत्यस्य संक्षिप्तोऽर्थः। जी। एवं गुहामध्ये तदवस्थान स्थलतया निर्दिष्टं परमव्योमापि विशिष्य इदन्तया प्रदर्शितम्। प्रदर्शनी। परमव्योमन् गुहायां यः परमव्योमः वर्तते परमव्योमन् अस्य विचारः श्वः करिष्यामः। नमो ब्रह्म ओम नमो ब्रह्म ओम नमो पदार्थाय उपानां सिद्धिहेतवे सच्चिदानंद रूपाय शिवाय परमात्मने ओम नमः शिवाय सततं पंचकृत्य विधायिने चिदानंद